லக்ஷ்மி சகஸ்ரத்திலே 9வது ஸ்தபகமான ஸ்ருங்கார ஸ்தபகம் சேவிக்கிறோம். அதற்கு முன்னால் சுவாமி தேசிகனின் ஸ்ரீஸ்ருதி ஸ்லோகம் சேவிப்பது மரபு. त्वामेवाहु कचिचित्तपरे त्वत्प्रियं लोकनाथं किं तैरन्तःकलिनमनिनैः किञ्चित् उत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां सुतीनां भावारूढौ भगवति युवां दंपति दैवतं नः. லக்ஷ்மி சகஸ்ரத்திலே 9வது ஸ்தபகமான ஸ்ருங்கார ஸ்தபகம். दुर्ज्ञेयमहिमा साम्हां दुक्तापि दुहितावतात् शृङ्गाररससर्वस्वं शेषशैलेश्वरस्य या. दुर्ज्ञेयमहिमा साम्हां दुक्ताप्ति दुहितावतात् शृङ्गाररससर्वस्वं शेषशैलेश्वरस्य या. विहितस्मरसौरभेण पद्मे विविधेनाम्बविलासचेष्टितेन अतिविस्मयम् आदतासि सौरेः अनुभूतापि चिरात् अपूर्ववत्वम्. कमले तव हन्तवीक्षितानां कुटिलिं न कबलीकृतं सदापि पणिशैलपदेर्न जातु चेतः प्रतीको भग्यम् उपैति वक्रिमाणम्. विषमायुधास्त्र सुषुमावहैरहो तव लोकमातर् अवलोकविभ्रमैः भगवान् अहीन्द्र नघवासुपाश्नुते तरसा मनोज्ञतरसात्विकश्रियम्. कलशाब्दिपुत्री बलशासनादिभिः निगमैरनादिविगमैरपि स्तुतः चलहेतुकेषु कलहेषु केशवः सभियातवैकम् अभियाचते वचः. स्तम्भतस्त्वयम् अवापसम्भवं यः पुरा नरहरिर्हरिप्रिये शम्भराहितविलासडम्बरैः स्तम्भम् अम्ब जनयत्ययं त्वयि. आहारिनेत्रं मम पश्यतो नया प्रसह्य चोरस्तलशक्तयेति किं प्रतिक्रियायै हरते रतेषु ते हरिर्हठात् अम्बरम् अम्बरं हसा. अम्बत्वम् अद्यन्तमुदारधोरु चमत्कृतिं दर्शयितुं प्रियाय अभ्यर्थयित्रे वृषम् आत्मनोऽपि कुचेलमित्राय तदासि चेलम्. बहिस्त्वाळीवर्गस्तव नवरतौ देवि परिणी करग्राहोन्मीलद्वलयरवशुश्रूषुरुषितः प्रियस्पर्शन्नन्धोन्मिषित भवति हस्तनिभृतैः कलत्वानोपेतैः कनकवलयैर्वञ्जितैः. हठात् क्रीडायुद्धे हरिसखि भवत्या कचभरे गृहीते कान्तेन ग्रहिडहृदयः काममदयः
मनोजन्मा मर्मावितमतकळ पुष्पकपटात् अवर्षद्बाणौकं प्रसवम् उपरिष्टान् मधुरिपोः आज्ञया च महसा हरेः करस्पर्शनेन मृदितपयोदरः देवि विक्षिपतिते स्रगुत्कलत् पुष्पमौक्तिकमयान् पयगणान् सरबसपरिरिप्सा सम्प्रमोच्चूनपीन स्तनशिथिरितबन्धा मञ्जुला कञ्जुलीते अतनु समरकेला अप्रयत्नात् प्रियेण धृततरमपनीता दुग्धसिन्धोस्तनूजे हरति तदिदमुच्चैर्हन्तचक्रावलेफं दिशति जननिकेतं मध्यदेशस्य चेति मदनयुधिकराभ्यामर्तितं युग्ममेतत् कुचतरनिभृतोस्ते गुप्यदेवाच्युतेन कठिनमुखनकक्षतानि शौरेः करयुगनिर्दयमर्दनानि चास्य भगवति सहमानयो प्रकामं तव कुचयोरुचितं क्षमादरत्वम् भीतं शीतकराद्रताङ्गमिथुनं नित्यानुशक्त्या सया मातर्व्यातततावकस्तनजनिं मानात् पुनश्चन्द्रमाः त्वत्प्राणे शनकात्मना कृतजनिस्तत्र प्रदत्ते क्षतं वैरं हन्त विरोधिनो किलमितो जन्मान्तरेऽप्यक्षतम् संयज्य सुन्दरि सुदर्शनपाञ्जजन्याति एकेन कण्ठम् इतरेण करद्वयेन सङ्गृह्णतस्तव कुचौ च मदम्बसौरेः नो शङ्खचक्रधरता विरतारतेऽपि भावत्कम् आचरति देवि हरावपूर्वं पाणिग्रहं विजनकेलिगृहं प्रविश्य लाजायितं विमुचितस्तनलोलहार व्याकीर्णमौक्तिकशयैर्ज्वलति स्मराग्नौ पञ्चायुधान् अपि विहाय तवाङ्गकेषु सञ्चारयन् स चतुरश्चतुरस्वहस्तान् कञ्जालये कथमहो मधुकैटभारिः पञ्चायुताजिम् अपि हर्षपरादकाशीत् क्रीडारणे तव कृता भजय स्मरेण सन्त्याजितेष्वपि च शार्ङ्गमुखायुधेषु कल्याणिकं सदमनः कमले विचित्रम् उत्तुङ्गचापलतया ननुयोजितोऽभूत् उपमर्तितयोर्वुरोजयोस्ते दयिताश्लेषदशासु मौक्तिकानां तव चन्दनरेणुनिर्विशेषं परिणामं प्रतिभेदिरे परागाः मायावादैस्तव तु वसिते देवि मत्वार्तिकारिणिः अङ्गाभ्यां वां विकटितम् अभूत् द्वैतम् आलिङ्गनेषु आविर्मुक्तावलिभिरचिरात् आश्रितं निर्गुणत्वं व्यक्ता चान्तःकरणहरणात् तादृकानन्दपूर्तिः
जलझायतने समस्तनाक प्रवरप्रौढनिबन्धनश्रमेण प्रियपाणिनियन्त्रणोचितायाः तव कण्ठातुदितास्तथा सुशब्दाः योगे पयोदितनये युवयोस्तदानीं शम्बालता जलतयोरिव सम्प्रवृत्ते उज्जृम्भितात् अदनुशुभासुकवेगनीता व्यक्तं श्रमाम्बुकणिकामय वृष्टिरासीत् चलद्गुणेष्वत्र पयोति जातेषु अद्रासमुक्तावलिषु प्रकम्पः रमे सदा राजकराप्तनाना हारेषु युक्तो धनुयुद्धकाले घाटं श्लिष्यति माधवे सकुदुकं क्रीडावनिं त्वां तथा युक्तं चम्पकगर्भसौरभशुभैरस्पन्ति मन्दानिलैः राजीवोपरि पर्यपादि सहसा लोलैरणीनां कुलैः आसीतम्बकदम्बकोलनिचयो यस्मादतो विस्मयः प्रसवमरुणबिम्बं क्रस्तमासीदकस्मात् परिपतितमुढूनां पङ्क्तिभिर्मेरुशृङ्गात् अभितिमिरवृत्ता भूतिन्दिरे चन्द्ररेखा तव च मधुचितश्च ध्वन्तयुद्धे प्रवृत्ते वपुषि मृदुतमेते वेदनामा जनीति प्रतिशमयिषिताभिप्रेयसा माधवेन विपुलपुलकबाली विश्वमातत्वतङ्गे तव दृढपरिरम्भात् स्वैरम् उन्मेमिषीति मधुमदनमनप्रहर्षहेतोः मनसि च यज्ञम् अनेकता विधाय ध्रुवम् अवभृतमज्जनं भवत्या जननि कृतं सुशिविश्रमाम्बुपूरैः साया साया सुरतविरदौ कान्तबाहान्तराळे विन्यस्यास्यं तव भगवती स्वाभसौख्यं भजन्त्याः फालोत्पन्न त्रमजलमिषत् चित्रगप्रस्तृतोऽस्मिन् श्रीवत्सोऽन्यः स भवति रमे यस्तु कस्तूरिबिन्दुः सञ्जातं नयनयुगे निरञ्जनत्वं नीरागस्फुटम् अभवत्तवातरेऽपि सम्पन्ना जननि कशेऽपि बन्धमुक्तिः सानन्दं रकसि हरेर्वुपासनेन मलयमुकुटी वाटी पाटीरकोटरनाटिनः सरसिजमधुस्यन्ता मन्दाकमर्षणहर्षिणः तव रतिभवं लुम्बत् अम्बश्रमं शयनीभवत् पणिपतिभिया मन्दं मन्दं चरन्त इवानिलाः वनजनिलये वारिक्रीटा दशासु दशानन दिशितवसनैराधन्वाने कुचेन कचेष्टितं क्षुपितमनसा दत्ता नादे त्वया शबरीपिया सरबसपरीरम्भारम्भा जयन्ति निरन्तराः सरसिजवने संलीनाया सगौतुकम् इन्दिरे सलिलविहृतौ सौरे लोले क्षणस्य मुखस्य ते
अलिकवलितालोलस्याम अलकस्य सरोरुहात् अलिकवलिताच्चैर्वालाट्यात् अभून्न पिताग्रहः युगपत् अहिमहीभृत् उन्मिषन्तं समन्तात् ऋतुगणमपि कृष्णं निर्विशन् निर्विशङ्कः सह विहरति लीलाभवत्या भवत्या मम जननि मुकुन्दो मञ्जुवल्लीगृहेषु कुसुमसरदनुर्ध्या दुङ्गढङ्कारशङ्खा करमधुकरशङ्खारब्धझङ्कारहृद्यान् पणिगिरिवनदेशान् पद्मनाभस्य पद्मे शपलयति कपीरैः त्वत्सहायो विहारैः साकं लोकपतिस्त्वया विहरते काकोदराद्रौ रमे सूनेशोरवने वने नयनयोरानन्दने चान्दने सम्भाश्लिष्टनवाम्बुदप्रमजुषाम् अङ्गे चिरं केकिनां नृद्धाडम्बर नुन्नपन्नगतया निर्दोषमन्दानिले कान्तोरन्तु मनस्त्वया सह रमे कामेन मुह्यन् हरिः श्यामां केळिवनीममं तरजनीं दूरीकृतार्गद्युतिं सन्ध्यारागमकेषु पल्लवगणं तद्घोरकांस्तारगाणि अन्दस्सन्दमसं लसन्मधुकरश्रेणीञ्च नाणीयसीम् त्वन्नादाख्या वहनविशतीभूतदत्तास्य दार्ढ्यं किञ्चित् कृत्या कलयितुमिवाकाङ्क्षता माधवेन पद्या साकं प्रणयकलहं तावकं चेत्तु कामे कामे देवी स्वयम् उपवने धन्यते बाणदानम् सोऽयं गायन् स्मरमनुमळि सस्वतव्यात भव्यात् सम्पश्यन्ति यमिह कबरी सौरपादापदन्तं जातोद्वेगा जगतदिभुवे क्षिप्त्रम् अप्रार्थिताभिः स्वैरं दत्से सरभसपरीरम्भम् अम्भोधिकन्ये मन्दं मन्दं वृषगिरितटीं स्वैरमाटीकमानः केलं केलं विमलहरिणां कानने काननेषु ग्राहं ग्राहं मृदुसुमनसः कौतुकीकैठभारिः वारं वारं तव विधनुते देवि मूर्धाभिषेकम् रागेणोपर्यनिशमुषितं पुष्पवद्यालतायाः प्रीत्या गृह्णन् कमपि कुदुकी पल्लवं पुल्लवक्त्रः सान्त्रामोदं चिकुरसुमन सन्निधानेन नीत्वा शार्ङ्गीहन्त श्रुतिशिरसि ते स्थापयत् अब्धिकन्ये धत्ते मातस्तव किल मुखे पाणिना दुर्निवार श्वेतेनासौ कमपि तिलकं कौतुकी श्रीनिवासः त्वन्तु श्वेतश्रुतिविघटित स्थानविन्यासमेनं वीक्ष्यादर्शे हससि दयितं मोघयत्नं विदग्धा शेषस्माभृत्तटवनचर श्यामजीमूतसङ्गे सम्लीयत्वां भ्रमयति हरिकल्पिता भेदमोहः तस्मिन् विद्युत्पटलजटिले
तं विचेतुं विशन्त्या व्यावृत्तिं ते विशतमविदन् सस्वयं वञ्चितोऽभूत्। भाले देहि पयोदरं करयुगे प्रावृत्त्वया याच्यताम् आश्लेषाभिरुचिं विदेहि न शशि तस्यास्मि किं तु स्वसा आस्ताम् उत्तरम् एततिदृगतरं याचामि वाचा स्वयं नास्त्यर्थो अधरयाञ्चेति चटुभिः पद्मे दिनोषि प्रियम्। पश्चात् उपेद्य परिहासकृते कराभ्यां दृष्टि तवाम्ब विपुले स्थगयन् सतेशं पाणिद्वयं मम न कृष्ण पिता न केळौ पर्याप्तमित् अहिगिरे पतिरेति लज्जाम्। तव लोकमातरवलोकवाघुरा मृगजालदृष्टियुगजाड्यकृद्गुणा ननु पारिचित्रम् अनुभावमाश्रिता हरिणा वितत्र हरिणायितं यतः स्वितचन्द्रिकया कयापि देवी स्मरसंवृद्धिपुषा सदोन्मिषन्त्या मधुसूदनमानसेन्दुकान्ते द्रवतां चन्द्रमस स्वसस्तनोषि तव स्तनं शैलघनं विनोदात् प्रसह्य गृह्णन् प्रभुरब्धिकन्ये पुरा मुरारी स्वकरोद्धृतस्य गोवर्धनस्य स्मृतवान् महाद्रेहे वल्लीतमालमिव विद्युदिवाम्बुवाहं माहेन्द्रनीलभवनं मणिदीपिकेव इन्दोकलेव गहनाङ्गणम् इन्दिरे त्वम् आश्लिष्य सौरिमयसे महतीम् अभिज्ञाम्। मदनतरुपल्लवानां मधुसूदनमानसालिकुसुमानां तत्कृततपःफलानां तव ललितानां जननि कस्तोदा मदनतरुपल्लवानां मधुसूदनमानसालिकुसुमानां तत्कृततपःफलानां तव ललितानां जननि कस्तोथा। इति श्रीमद्वेङ्कटाद्रिविरचिते श्रीलक्ष्मीसहस्रे शृङ्गारस्तबकः।